तत्सत्। श्रीमते रामचंद्राय नमः। ओं परमहंसास्वादित चरणकमलचिन्मकरन्दाय भक्तजनमानसनिवासाय श्रीरामचंद्राय नमः। वागीसा यस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवित् तं नृसिंहमहं भजे। विश्वसर्ग विसर्गादि नवलक्षणलक्षितं श्रीकृष्णाख्यं परं धामं जगद्धाम नमामि तत्। प्रह्लाद नारद पराशर पुण्डरीक व्यासंबरी ससुक सौनक भीष्म दालिभ्यं रुक्मांगदार्जुन वसिष्ठ विभीषणादीन् पुण्यानिमन् परम भागवतान् नमामि। श्री सीतानाथ समारंभं श्रीरामानन्दार्य मध्यमम् अस्मदाचार्य पर्यन्तं वन्दे श्री गुरु परम्परं। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। अथ त्रयोदशोऽध्यायः। सुत उवाच विदुरस्तीर्थयात्रायां मैत्रेयादात्मनो गतिं ज्ञात्वा गद्धास्तिनपुरो तया वाप्तो विवित्सितः। जावतः कृतवान् प्रश्नान् क्षत्ता कौसारवाग्रतः। जातैकभक्तिर्गोविन्दे तेभ्यश्चोपररामः। तं बन्धुमागतं दृष्ट्वा धर्मपुत्रः सहानुजः। धृतराष्ट्रजुयुत्सुश्च सुतः सारद्वतः पृथा। गान्धारी द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपी। अन्यश्च जामयः पाण्डुर्ज्ञातयः ससुता स्त्रियः। प्रत्युजग्मु प्रहर्षेण प्राणं तन्व इवागतम्। अभिसंगम्य विधिवत् परिस्वङ्गाभिवादनैः मुमुचुः प्रेम बाष्पौघं विरहोत्कण्ठ्यकातरः। राजा तमरहयाञ्चक्रे कृतासनपरिग्रहम्। तं भुक्तवन्तं विश्रान्तमासिनं सुखमासिने। प्रश्रयावनतो राजा प्राह तेषां च शृण्वताम्। युधिष्ठिर उवाच अपि स्मरतनो जुष्मत् पक्षच्छाया समेधितान्। विपद्गणान् विसज्ञादेर्मोचिता यत् समातृकाः। कया वृत्त्या वर्तितं वश्चरद्भिः क्षितिमण्डलं। तीर्थानि क्षेत्रमुख्यानि सेवितानि ह भूतले। भवद्विधा भागवतास्तीर्थभूता स्वयं विभो। तीर्थे कुर्वन्ति तीर्थानि स्वान्तस्तेन गदाभृता। अपि न सुहृदस्तात बान्धवा कृष्णदेवताः। दृष्टाः श्रुता वा यदवः स्वपुर्ज्या सुखमासते। इत्युक्त धर्मराजेन सर्वं तत्समवर्णयत्। यथानुभूतं क्रमशो विना यदुकुलक्षयं। नन्वप्रियं दुर्विसहं नृणां स्वयमुपस्थितं। नावेदयत् सकरुण दुःखितान् द्रष्टुमक्षमः। कञ्चित्कालमथावात्सीत् तत्कृतो देववत्सुखं। भ्रातुर्ज्येष्ठस्य श्रेयस्कृत् सर्वेषां प्रीतिमावहन्। अबिभ्रतर्ज्यमादण्डं यथा बदघकारिषु। यावद्दधार शूद्रत्वं शापाद्वर्षशतं यमः। युधिष्ठिरो लब्धराज्य दृष्ट्वा पौत्रं कुलन्धरं। भ्रातृभिर्लोकपालाभिर्मुमुदे परयाश्रया। एवं गृहेषु सक्तानं प्रमत्तानं तदीहया। अत्यक्रामदभिज्ञातः कालः परमदुस्तरः। विदुरस्तदभिप्रेत्य धृतराष्ट्रमभाषत। राजनिर्गम्यतां शीघ्रं पश्येदं भयमागतं। प्रतिक्रिया न जस्येह कुतश्चित् करिचित् प्रभो। स एव भगवान् कालः सर्वेषां न समागतः। येन चैवाभिपन्नोऽयं प्राणैः प्रियतमैरपि। जनः सद्य वियुज्येत किमु तान्यैर्धनादिभिः। पितृभ्रातृसुहृत्पुत्रा हतास्ते विगतं वयः। आत्मा च जरयाग्रस्त परगेहमुपाससे। ओहो महीयसी जन्तर्जीवितासायया भवन्। भीमापवर्जितं पिण्डमादत्ते गृहपालवत्। अग्निनिसृष्टो दत्तश्च गरोदाराश्च दूषिताः। कृतं क्षत्रं धनं येषां तद्दत्तैरसुभिक्रियम्। तस्यापि तव देहोऽयं कृपणस्य जिजीविषोः।
परैत्यन्निच्छतो जीर्णो जरया वाससि इव गतस्वार्थमिमं देहं विरक्त मुक्तबन्धनः अभिज्ञात गतिर्जह्यात् सवैधीर उदाहृतः जस्वकात् परतो वेह जात निर्वेद आत्मवान् हृदय कृत्वा हरिं गेहात् प्रव्रजेत् स नरोत्तमः अथोदीचिं दिशं जातु स्वैरज्ञातर्गतिर्भवन् इतोर्वाक्प्रायसः काल पुमां गुणविकर्षणः एवं राजा विदुरेणानुजेन प्रज्ञाचक्षुबोधित आजमीढ छित्त्वा स्वेषु स्नेहपाशान्द्रढिम्नो निश्चक्राम भ्रातृसन्दर्शिताध्वा पतिं प्रयन्तं सुबलस्य पुत्री पतिव्रता चानुजगाम साध्वी हिमालयं न्यस्तदण्डप्रहर्षं मनस्विनामिव सत्सम्प्रहारः अजातशत्रुकृतमैत्रहुताग्नि विप्रान्नत्वा तिलोगो भूमिरुक्मैः गृहं प्रविष्ट गुरुवन्दनाय न चापश्यत् पितरौ सौबलिं च तत्र संजयमासीनं पप्रच्छोद्विग्नमानसः गावल्गणेनोस्ता क्वनस्तातो वृद्धो हि नश्च नेत्रयः अम्बा च हतपुत्रार्था पितृभ्य को गतः सुहृत् अपि मया कृतप्रज्ञे हतबन्धु सभार्यया आसं समान समलं गंगायां दुक्षितोपतत् पितर्ज्युपरते पाण्डौ सर्वन्न सुहृन्न शिशून् अरक्षतां व्यसनत पितृभ्यो को गतावितः सुतोवाच कृपया स्नेहवैक्लव्यात् सुतो वीरहकर्षितः आत्मेश्वरमचाक्ष्याणो न प्रत्याहाति पीडितः विमृज्या शृणिपाणिभ्यां विष्टभ्यात्मनमात्मना अजातशत्रुं प्रत्युचे प्रभो पादावनुस्मरन् संजय उवाच नाहं वेद व्यवसितं पित्रोर्वकुलनन्दन गान्धर्ज्या वा महाबाहो मुसितोऽस्मि महात्मभिः अथा जगाम भगवान् नारद सह तुम्बुरुः प्रत्युत्थायाभिवाद्याः सानुजोऽभ्यर्चयन्निव युधिष्ठिर उवाच नाहं वेद गतिं पित्रो भगवन् को गतावितः अम्बा वाहत पुत्रार्ता को गता च तपस्विनी कर्णधार इवापारे भगवान् पारदर्शकः अथा बभासे भगवान् नारदो मुनिसत्तमः मां कञ्चन शुचेराजन् जदीश्वरवशं जगत् लोकासपाला यस्ये मे वहन्त बलिमीशितुः स संजुनक्ति भूतानि स एव विजुनक्ति च यथा गावो नसी प्रोता स्तन्त्यां बद्धा स्वदामभिः वाक्तन्त्यानामभिर्बद्धा वहन्ति बलिमीशितुः यथा क्रीडोपस्कराणां संजगो विगमावैभिः इच्छया क्रीडितु स्यातं तथैवेशेच्छया नृणां जन्मन्यसे ध्रुवं लोक मध्रुवं वा न चोभयं सर्वथा न हि शोच्यास्ते स्नेहादन्यत्र मोहजात् तस्माज्जैहङ्गवैक्लव्यमज्ञानकृतमात्मनः कथं त्वन्नाथा कृपणा वर्तरंस्ते च मां विना कालकर्मगुणाधीनो देहोऽयं पञ्चभौतिकः कथमन्यास्तु गोपायेत् सर्पग्रस्तो यथा परम् अहस्तानि सहस्तानामपदानि चतुष्पदं फल्गुनी तत्र महतं जीवो जीवस्य जीवनं तदिदं भगवान् राजन्नेक आत्मात्मनं सुकृत् अन्तरोऽन्तरनन्तरो भाति पश्य तं माययोरुधा सोऽयमद्य महाराज भगवान् भूतभावनः कालरूपावतीर्णस्यामभावाय सुरद्विषं निष्पादितं देवकृत्यमवशेषं प्रतीक्षते तावदीयूयमवेक्षेध्व भवेज्जावदिहेश्वरः धृतराष्ट्र सह भ्रात्रा गान्धार्ज्या च सौभार्यया दक्षिणेन हिमवत ऋषीणामाश्रमं गतः स्रोतोभिसप्तभिर्जावैत् स्वधुनिर्सप्तधा व्यधात् सप्तानां प्रियते नाना सप्तस्रोत प्रचक्यते स्नात्वानुशवनं तस्मिन् हुत्वा चाग्निं यथाविधि अभक्ष्य उपसन्तत्मा स्वास्ते विगते क्षणः जितासन जितश्वास प्रत्याहृत षडिन्द्रियः हरिभावनया ध्वस्त रजसत्वस्तमोमलः
विज्ञानात्मनि संयोज्य क्षेत्रज्ञे प्रविलाप्यतं ब्रह्मण्यात्मनमाधारे घटम्बरमिवाम्बरे ध्वस्तमाया गुणोदरको निरुद्ध करणाशयः निवर्तिताखिलाहार आस्ते स्थाणुरिवाचलः तस्यान्तरायो मयि बाभुः संन्यस्ताखिलकर्मणः सभा अद्यतनाद्राजन् परतः पंचमे हनि कलेवरं हास्यति त्वं तच्च भस्मी भविष्यति दैहमानग्निभिर्देहे पत्युपत्नी सहोट्टजे बहिस्थिता पतिं सद्भि तमग्निमनुपेक्ष्यति विदुरस्तु तदाश्चर्यं निशाम्य कुरुनन्दन हर्षशोकजुतस्मात् गन्तातीर्थनिषेवकः इत्युक्त्वाथारुहत् स्वर्गं नारद सह तुम्बुरुः युधिष्ठिरो वचस्तस्य हृदि कृत्वा जहाच्छुचः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषयोपाख्याने त्रयोदशोऽध्यायः श्रीकृष्णार्पणमस्तु। अथ चतुर्दशोऽध्यायः सुत उवाच सम्प्रस्थिते द्वारकायां जिष्णो बन्धो दिदृक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विचेष्टितं व्यतीता कतिचिन्मासास्तदा नायात्ततोऽर्जुनः ददर्श घोररूपाणि निमित्तानि कुरुद्वः कालस्य च गतिं रौद्रं विपर्यस्त तु धर्मिणः पापीयसीं नृणां वर्तं क्रोधो लोभानृतात्मनं जिह्मप्रायं व्यवहृतं साठ्यमिश्रं च सौहृदं पितृमातृसुहृद्भ्रातृदम्पतीनां च कल्कनं निमित्तान्यत्यरिष्टानि काले त्वनुगते नृणां लोभाद्य धर्म प्रकृतिं दृष्टो वाचानुजं नृपः। युधिष्ठिर उवाच सम्प्रेषित द्वारकायां जिष्णुबन्धो दिदृक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विचेष्टितं गता सप्ताधुना मासा भीमसेन तवानुजः नायाति कस्य वा हेतुर्नाहं वेदेदमञ्जसा अपि देवर्षिणादिष्टः सकालोऽयमुपस्थितः यदात्मनोऽङ्गमाक्रीडं भगवानुत्सिसृक्षति यस्मान्न सम्पदो राज्यं दाराप्राणाकुलं प्रजा आसन् सपत्नविजयो लोकश्च जदनुग्रहात् पश्योत्पातान्नरव्यघ्र दिव्यान् भौमान् सदैहिकान् दारुणान् संसतो दूराद्भयं नो बुद्धिमोहनम् उर्वक्षीवाहवो मह्यं स्फुरन्त्यङ्ग पुनः पुनः वेपथुश्चापि हृदये आराध्यस्यन्ति विप्रियं शिवै स्वद्यन्तमादित्यमभिरौत्य नलानना मामङ्गसारमेयोम अभिरे भत्यभिरुवत् सस्ताः कुर्वन्ति मां सव्यं दक्षिणं पशवो परे बाहंश्च पुरुषव्यघ्र लक्षये रुदतो मम मृत्युदूत कपतो यमो लुकः कम्पयन्मनः प्रत्युलूकश्च कुह्वान्यैरनिद्रौ शून्यममिच्छतः धूम्रादिश परिधय कम्पते भूसहाद्रिभिः निर्घातश्च महांस्तात साकं च स्तनयित्नुभिः वायुर्वाति खरस्पर्शो रजसा विसृजं स्तम अश्रुवर्षन्ति जलदा विभस्तमिव सर्वतः सूर्यं हतप्रभं पश्य ग्रहमर्दं मिथो दिवि सशङ्कुलैर्भूतगणैर्ज्वलिते इव रोदसी नद्यो नदाश्च क्षुभिताः सरांसि च मनांसि च न ज्वलत्यग्निराज्येन कालोऽयं किं विधास्यति न पिबन्ति स्तनं वत्सा न दुह्यन्ति च मातरः रुदन्त्यश्रुमुखा गावो न हृष्यन्तु सभाव्रजे दैवतानि रुदन्तीव स्युद्यन्ति ह्युच्चलन्ति च इमे जनपदग्रामा पुरोद्यानाकराश्रमाः भ्रष्टश्रियो निरानन्दा किमघं दर्शयन्ति नः मन्य एतैर्महोत्पातैर्नूनं भगवतः पदै अनन्यपुरुष श्रीभिर्हिना भूर्हतसौभगा इति चिन्तयतस्तस्य दृष्टारिष्टेन चेतसा राज्ञः प्रत्यागमद्ब्रह्मन् जदुपूज्या कपिध्वजः तं पादयोर्निपतित मयथा पूर्वमातुरम् अधोपदनमबिन्दुन्
सृजन्तं नयनाब्जयोः विलोक्योद्विग्नहृदयो भिक्षाय मनुजं नृपः पृच्छति स्म सुहृन्मध्ये संस्मरन्नारदेरितं युधिष्ठिर उवाच कच्चिदानर्थपूज्यं न स्वजना सुखमासते मधुभोजादसरहरः सत्त्वतान्धकवृष्णयः सुरो मातामह कच्चित् स्वस्त्यस्ते बाथमारिष मातुलसानुज कच्चित् कुशल्यान कदुन्दुभिः सप्तस्वसारस्तपत्न्य मातुलन्य सहात्मजः आसते सस्नुषा क्षेमं देवकी प्रमुखा स्वयं क्वचिद्राजा हुको जीव त्यसत्पुत्रस्य चानुज हृदि कससुतो क्रूर जयन्त गदसारणः आसते कुशलं कच्चित् जे च शत्रुजिदादयः कच्चिदस्ते सुखं रामो भगवान् सत्वतं प्रभु प्रद्युम्न सर्ववृष्णीनं सुखमस्ते महारथः गम्भीररयनिरुद्ध वर्धते भगवान्नुत सुषेणश्चारुदेष्णश्च शम्भो जाम्बवती सुत अन्ये च कार्ष्णिप्रवरः सपुत्रा वृषभादयः तथैवानुचरा सौरे श्रुतदेवद्धवादयः सुनन्दनन्दशीर्षण्या ये चान्ये सत्त्वतरषभाः अपि स्वस्त्यासते सर्वे रामकृष्णभुजाश्रयाः अपि स्मरन्ति कुशलमस्माकं बद्धसौहृदाः भगवानपि गोविन्द ब्रह्मण्य भक्तवत्सलः कच्चित्पुरे सुधर्मायं सुखमस्ते सुहृद्भृतः मङ्गलाय च लोकानं क्षेमाय च भवाय च आस्ते यदुकुलं भोदा वाद्यनन्त सखा पुमान् जद्बाहुदण्डगुप्तायं स्वपूज्यं जदवोर्चिताः क्रीडन्ति परमानन्दं महापौरुषिका इव जत्पाद शुश्रूषण मुख्य कर्मणा सत्यादयो दिष्टसहस्रजोषितः निर्जित्य संख्ये त्रिदशंस्तदाशिषो हरन्ति वज्रायुधवल्लभोचिताः जद्बाहुदण्डाभ्यनुदयानुजीविनो यदुप्रवीराय कुतो भयामुहुः अधिक्रमन्त्य घ्रिविराहृतं बलात् सभां सुधर्मां सुरसत्तमोचिताम् कच्चित्ते नामयं तात भ्रष्टतेजा विभासि मे अलब्धमानवज्ञात किं वा तात चिरोषितः कच्चिन्नाभियतो भावे शब्दादिभिरमङ्गलैः न दत्तमुक्तमर्थभ्य आशयाद्यत्प्रतिश्रुतं कच्चित्त्वं ब्राह्मणं बालं गां वृद्धं रोगिणं स्त्रियं शरणोपसृतं सत्त्वं नात्यक्षि शरणप्रदः कच्चित्त्वनागमो गम्यं वा सत्कृता स्त्रियं पराजितो बाथो भवान् नत्वो मैर्ना समैपथि अपि स्वत्पर्य भुङ्क्त्वास्त्वं सम्भोज्यन् वृद्धबालकन् जुगुप्सितं कर्मचित् किञ्चित् कृतवान्न यदक्षमं कच्चित् प्रेष्ठतमेनाथ हृदयेनात्मबन्धुना शून्योऽस्मि रहितो नित्यं मन्यसे तेऽन्यथा नरो इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे युधिष्ठिरवितर्को नाम चतुर्दशोऽध्यायः श्रीकृष्णार्पणमस्तु। अथ पञ्चदशोऽध्यायः सुत उवाच एवं कृष्णसखा कृष्ण भ्रात्रा राज्ञा विकल्पितः नानाशङ्कास्पदं रूपं कृष्ण विश्लेषकर्षितः शोकेन शुष्यद्वदन हृत्सरोजो हतप्रभ विभुं तमेवानुध्यानन् शक्नोत् प्रतिभासितुं कृच्छ्रेण संस्तभ्य शुचः पाणिना मृज्यनेत्रयोः परोक्षेण समुन्नद्ध प्रणयोत्कण्ठ्यता कातरः सख्यं मैत्रीं सौहृदं च सारथ्यादिषु संस्मरन् नृपमग्रजमित्याह बाष्पगद्गदया गिरा अर्जुन उवाच वञ्चितोऽहं महाराज हरिणा बन्धुरूपिणा येन मे पहृतं तेज देव विस्मापनं महत् यस्य क्षणवियोगेन लोकह्यप्रियदर्शनः उक्थेन रहितो ह्येष मृतक प्रच्यते यथा
यत्संश्रयाद्रुपदगेहमुपागतानं राज्ञं स्मयंवरमुखे स्मरदुर्मदानं तेजोहृतं खलु मयाभिहतश्च मत्स्य सज्जीकृतेन धनुषाधिगता च कृष्णा यत्सन्निधावहमुखण्डवयज्ञयेदा मिन्द्रं च सामरगणं तरसा विजित्य लब्धा सभामयकृताद्भुतशिल्पमाया दिग्भ्यहरन् नृपतयो बलिमध्वरेते जत्तेजसा नृपशिरङ्घ्रिमदन्मखार्थे आर्योनुजस्तवगता युतसत्त्ववीर्यः तेनाहृता प्रमथनाथमखाय भूपा जन्मोचितास्तदनयन् बलिमध्वरेते पत्न्यास्तवादिमखक्लुप्तमहाभिषेक श्लाघिष्टचारुकवरं कितवै सभायं स्पृष्टं विकर्ज्य पदयो पतिताश्रुमुख्या यस्तत्श्रियो कृतहते स विमुक्तकेशः यो नो जुगोप वनमेत्य दुरन्तकृच्छ्रात् दुर्वाससोरिविहिता दयुताग्रभुज सा कन्नशिष्टमुपजुज्य यतस्त्रिलोकीं तृप्ता ममंस्तसलिले विनिमग्नसङ्घः यत्तेजसाथ भगवान् युधिशूलपाणिर्विस्मार्पित सगिरिजोस्तमदान्निजां मे अन्येऽपि चाहममुनैव कलेबरेण प्राप्तो महेन्द्र भवने महदासनार्धं तत्रैव मे विहरतो भुजदण्डजुग्मं गाण्डीवलक्षण मरातिवधाय देवः सेन्द्राश्रिता जदनुभावितमोजमीढ तेनाहमद्यमुषित पुरुषेण भुम्ना यदबान्धव कुरुबलाब्धिमनन्तपार मेको रथेन ततरे हमतार्ज्यसत्त्वं प्रत्याहृतं बहुधनं च मया परेशं तेजस्पदं मणिमयं च हृतं शिरोद्भ्यः यो भीष्मकर्णगुरुशल्यचमोऽस्वदभ्र राजन्यवर्ज्यरथमण्डलमण्डितासु अग्रे चरो मम विभोरथयूथपाना मायुर्मनं सिचदृशं सह ओज आर्चत् यत्तोऽस्सु मा प्रणिहितं गुरुभीष्मकर्ण न प्रतृगर्तसलसैन्धव बाल्लिकाद्यै अस्त्राण्यमोघमहिमा निरूपितानि नोपस्पृशन्नृहरि दासमिवासुराणि सौत्ये वृत कुमतिनात्मद ईश्वरो मे यत्पादपद्ममभवाय भजन्ति भव्याः मां श्रान्तबाहमरयो रथिनो भुविष्ठं न प्रारहन् जदनुभावनिरस्तचित्ताः नरमन्युदार रुचिरस्मितशोभितानि हे पार्थ हे अर्जुन सखे कुरु नन्दनेति सञ्जल्पितानि नरदेव हृदि स्पृशानि स्मर्तुर्लुण्ठति हृदयं मम माधवस्य सज्जासनाटन विकत्थ न भोजनादि सैक्याद्वयस्य गतवानिति विप्रलब्धः सख्यु सखेव पितृवत नयस्य सर्वं सेहे महान्महितया कुमरे कुमतेरङ्गरघं मे सोऽहं नृपेन्द्ररहित पुरुषोत्तमेन सख्या प्रियेण सुहृदा हृदयेन शून्यः अध्वनुरुक्रमपरिग्रहमङ्गरक्षन् गोपैरसद्भिरबले विनिर्जितोऽस्मि तद्वै धनुस्तैषव शरथो हयास्ते सोऽहं रथी नृपतयो यत आनमन्ति सर्वं क्षणेन तदभूदसदीसरिक्तं भस्मन्हुतं कुहकराद्धमिवोत्तमुष्यं राजंस्त्वयाभिपृष्टानं सुहृदं न सुहृत्परे विप्रशापविमूढानं निघ्नतं मुष्टिभिर्मथ वारुणीं मदिरं पीत्वा मदन्मथित चेतसम् अजानतामिवाभ्येन्यचतुपञ्चावशेषिताः प्रायेणैतद्भगवत ईश्वरस्य विचेष्टितं मिथो निघ्नन्ति भूतानि भावयन्ति जजन्मिथ जलौकसं जले जद्वन् महान्तो दन्त्यणीयसा दुर्बलान् बलिनो राज्यन् महान्तो बलिनो मिथ एवं बलिष्ठैर्जदुभिर्महद्भिरितरान् विभु जदुञ्जदुभिरन्यैन्यं भूवारान् सञ्जहारः देशकालार्थयुक्तानि हृतापोपशमानि च
हरन्ति स्मरतश्चित्तं गोविन्दाभीतानि मे। सुत उवाच एवं चिन्तयतो जिष्णु कृष्णपाद सरोरुहं सौहार्देनातिगाढेन शान्तासीत् विमला मतिः। वासुदेवं परिबृंहि रत्तरं हसा भक्त्या निर्मिथिता शेष कषायधिषणोऽर्जुनः। गीतं भगवता ज्ञानं जज्जत् संग्राममूर्धनि कालकर्मो तमोरुद्धं पुनरध्यगमद्विभु। विशोक ब्रह्म संपत्त्या संच्छिन्नद्वैत संशय लीना प्रकृतिनैर्गुण्या दलिंगत्वाद संभव। निशम्य भगवन्मार्गं संस्थं यदुकुलस्य च स्वपथाय मतिं चक्रे निभृतात्मा युधिष्ठिर। वृथाप्यनुसृत्य धनञ्जयोदितं नाशं यदूनं भगवद्गतिं च तम् एकान्तभक्त्या भगवत्यधोक्षजे निवेशितात्मा परराम संश्रुते। यया हरद्भुरो भुवो भारं तं तनुं बीजहावजः कंटकं कंटकेनैव द्वयं चापि सितु समं। यथा मत्स्यादिरूपाणि धत्ते जह्याद् यथा नट भूवारः क्षपितो जेन जहौ तच्च कलेवरं। यदा मुकुन्द भगवानिमां महिं जहौ सुतन्वा श्रवणीय सत्कथा तदा हरे वा प्रतिबुद्धचेतसा मधर्म हेतु कलिरन्वर्तत। युधिष्ठिरस्तत्परिसर्पिणं बुध पुरे च राष्ट्रे च गृहे तथात्मनि विभव्य लोभन् मृतजन् जिन्महिंसना यधर्मचक्रं गमनाय पर्यदात्। स्वराट्पौत्रं विनीतमात्मनः सुसमं गुणैः त्वया निव्यापतिं भूमेरभ्यसिञ्चत् गजाह्वये। मथुरायां तथा वज्रं सुरसेनापतिं तथा प्राजापत्यां निरूप्येष्टि मग्नेन पीपदीश्वरः। विसृज्य तत्र तत्सर्वं दुकुलबलयादिकं निर्ममो निरहङ्कार सच्छिन्नाशेषबन्धनः। वाचं जुहाव मनसि तत्प्राण इतरे च तं मृत्यापपानं तो स्वोत्सर्गं तं पञ्चत्वे ह्यजोहोऽभीत्। तित्वे हुत्वा च पञ्चत्वं तच्चैकत्वे जुहोन्मुनिः सर्वमात्मन्यजुहावीत्। ब्रह्मण्यात्मनमव्यये चिरवासा निराहारो बद्धवाङ्मुक्तमूर्धज दर्शयन्नात्मनो रूपं जडन्मत्त पिशाचव। अनपेक्ष्यमाणो निरगाद शृण्वन् बधिरो यथा उदीचिं प्रविवेशासं गतपूर्वं महात्मभिः। हृदि ब्रह्म परं ध्यायन्नावर्तेत यतो गतः। सर्वे तमनु निर्जग्मुर्भ्रातरः कृतनिश्चयाः कलिना धर्ममित्रेण दृष्ट्वा स्पृष्टा प्रजा भुवि। ते साधुकृत सर्वार्था ज्ञात्वात्यन्तिकमात्मनः मनसा धारयामासुर वैकुण्ठचरणाम्बुजं। तद्ध्यानोद्रिक्तया भक्त्या विशुद्धाधिषणा परे तस्मिन्नारायणपदे एकान्तमतयो गतिम् अवापुर्दुरवापान्ते असद्भिर्विषयात्मभिः। विद्धूतकल्मषा स्थानं विरजेनात्मनैव नैव हि। विदुरोऽपि परित्यज्य प्रभासे देहमात्मवान् कृष्णावेशेन तच्चैत पितृभिः स्वक्षयं जजौ। द्रौपदी च तदाज्ञाय पतिनाम नपेक्षतान् वासुदेवे भगवती एकान्तमतिरापतं। य श्रद्धये तद्भगवत्प्रियाणं पाण्डवसुतानामिति सम्प्रयाणम्। शृणोल्यलं स्वस्त्ययनं पवित्रं लब्ध्वा हरौ भक्तिमुपैति सिद्धिम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे पाण्डवस्वर्गारोहणं नाम पञ्चमोऽध्यायः। श्रीकृष्णार्पणमस्तु। अथ षोडशोऽध्यायः। सुत उवाच ततः परीक्षिद्विजवर्ज्य शिक्षया महिं महाभागवत शशाह। यथा हि श्रुत्यामभिजातकोविदः समादिशन् विप्रमहद्गुणस्तथा स उत्तरस्य तनयामुपयेमैवा इरावतीं जनमेजयादिंश्चतुरस्त्यामुत्पादयत्सुतान्। आजहार स्वमेधं स्त्रीन् गङ्गायां भूरिदक्षिणन् सारद्वतं गुरुं कृत्वा देवं क्षत्राखिगोचरा। निजग्राहौ जसा वीर कलिं दिग्विजये क्वचित् नृपलिङ्गधरं शूद्रं घ्नन्तं गोमिथुनं पदा। शौनक उवाच कस्य हेतो निजग्राह
कलिं दिग्विजयेन नृप नुद्देव चिन्नदृक्शूद्रको सौगांज पदानहन तत्कथ्यतां महाभाग यदि कृष्णकथाश्रयं अथावस्य पदं भोज मकरन्दलिहां सतां किमन्यै रसदालापे रुयिरायुषो यत्सद्व्यय क्षुद्रायुषं नृणमङ्गमर्त्यानामृतमिच्छताम् इहोपहूत भगवान् मृत्यु सामित्रकर्मणि न कस्मिन्म्रियते तावज्जावदस्त इहान्तक एतदर्थं हि भगवानाहुत परमर्षिभिः ओहो नृलोके पीयेत हरिलीलामृतं वचः मन्दस्य मन्दप्रज्ञस्य वयो मन्दायुषश्च वै निद्रया ह्रियते नक्तं दिवा च व्यर्थकर्मभिः सुतौवाच यदा परीक्षित् कुरुजाङ्गले वसत् कलिं प्रविष्टं निजचक्रवर्तिते निशम्य वार्ता मनति प्रियं तत सरासनं संयुगसौण्डिरा ददे सोलं कृतं श्यामतुरङ्गयोजित रथं मृगेन्द्र ध्वजमाश्रितः पुरा वृथो रथस्व द्विपपत्तियुक्तया स्वेशेनया दिग्विजयाय निर्गतः भद्राश्वं केतुमालं च भारतं चोत्तरं कुरुन् किं पुरुषादीनि वर्षाणि विजित्य च गृहे बलिं तत्र तत्रोपसृण्वानः स्वपूर्वेशं महात्मनं प्रगीयमाणं च यशः कृष्णमाहात्म्यसूचकम् आत्मानं च परित्रातमश्वत्थानस्त्रतेजस स्नेहं च वृष्णिपार्थानं तेषां भक्तिचकेशवे तेभ्यः परमसन्तुष्ट प्रीत्य जृम्भितलोचनः महाधनानिवासंसि ददौ हारन् महामना सारथ्यपारस दशेवन सख्यदौत्य वीरासनानुगमन स्तवन प्रणामन् स्निग्धेषु पाण्डुषु जगत्प्रणतिं च विष्णो भक्तिं करोति नृपतिश्चरणारविन्दे तस्यैवं वर्तमानस्य पूर्वे संवृत्तिमन्वहं नातिदूरे क्रीडाश्चर्यं यदासीत् तन्निबोध मे धर्मपदेनैक धर्मे पदैकेन चरन् विच्छायामुपलभ्यगं पृच्छति स्मश्रुवदनं विवस्तामिव मातरं धर्म उवाच कच्चिद् भद्रे नाम यमात्मनस्ते विच्छाया सिम्लायते सन्मुखेन आलक्ष्ये भवन्ति मन्तराधिं दूरे बन्धुं शोचसि कञ्चनं वा पादैर्न्यूनं शोचसि मैकपाद मात्मानं वा वृषणैर्वक्ष्यमाणम् आहो सुरादीन् हृतजज्ञभागन् प्रजा उतस्मिन् घवत्यवर्षति आरक्ष्यमाणः स्त्रिय उर्विबालन् शोचस्यथो पुरुषा दैरिवर्तन् वाचं देवीं ब्रह्मकुले कुकर्म प्रियब्रह्मण्ये राजकुले कुलाग्र्यन् किं क्षत्रबन्धुं कलिनोपसृष्टन् राष्ट्राणि वा तैरवरोपितानि इतस्ततो वासनपानवासः स्नानो व्ययान्मुख जीवलोचनं यदबम्बते भूतभरावतार कृतावतारस्य हरे धरित्री अन्तर्हितस्य स्मरति विसृष्टा कर्माणि नर्बाण विलम्बितानि इदं मम चक्षुतवाधिमूलं वसुन्धरे जेन विकर्षितासि कालेन वाते बलिनं बलीयसा सुरार्चितं किं कृतमं वसौभगं धरण्योवाच भवान् हि वेद तत्सर्वं जन्मं धर्मानुपुच्छसि चतुर्भिः वर्तसे येन पादैर्लोक सुखावहि सत्यं शौचं दया क्षान्ति त्यागं सन्तोषार्जवम् समोदमस्तपसाम्यं तितिक्षोपरतिश्रुतं ज्ञानं विरक्तेरैश्वर्यं शौर्यं तेजबलं स्मृति स्वातन्त्र्यं कौशलं कान्तिर्धैर्यं मादर्भमेव च प्रागल्भ्यं प्रश्रयशीलं सह ओजबलं भग गाम्भीर्यं स्थैर्यमास्तिक्यं कीर्तिर्मानोऽनहं कृते एते चान्य च भगवन्नित्या जत्र महागुणा प्रार्थ्या महत्त्वमिच्छद्भिर्न बीयन्ति स्म कैर्चित् तेनाहं गुणपत्रेण श्रीनिवासेन सम्प्रतं शोचामि रहितं लोकं पाप्माना कलिनेक्षितम् आत्मानं चानुशोचामि भवन्तं चामरोत्तमं देवान् पितॄन् साधून् सर्वान् वर्णांस्तथां श्रमन् ब्रह्मादयो बहुतिथं यदपाङ्गमोक्ष कामस्तपं समचरन् भगवत्प्रपन्ना सा श्रीस्ववासमरविन्दवनं विहाय जत्पादसौभगमलं भजतेऽनुरक्ता
तस्याहमब्जकुलिशङ्कुशकेतुकेते श्रीमत्पदैर्भगवत समलङ्कृताङ्गी त्रिनत्यरोच उपलभ्य ततो विभूतिं लोकान् समं व्यसृजद्दुत् स्मयतिं तदन्ते जो वै ममाति भवा भरमासु रवं सरज्ञा मक्षौहिणी सतप्मपा नुददात्मतन्त्रः त्वं दुःस्थमून पदमात्मनि पौरुषेण सम्पादयन् यदुसुरम्य बिभ्रदमङ्गम् का वा सहेत विरहं पुरुषोत्तमस्य प्रेमावलोकरुचिर स्मितबल्गुजल्पैः स्थैर्यं समानमहरन् मधुमानिनीनं रोमत्सवो मम यदङ्घ्रिविटङ्कितायाः तयोरेवं कथो योतः पृथिवी धर्मयोस्तदा परीक्षिन्नाम राजर्षि प्राप्तः प्राचीं सरस्वतीम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे पृथ्वीधर्मसंवादो नाम षोडशोऽध्यायः। श्रीकृष्णार्पणमस्तु। अथ सप्तदशोऽध्यायः। सुत उवाच तत्र गोमिथुनं राजा हन्यमानमनाथवत् दण्डहस्तं च वृषलं ददृशे नृपलाञ्छनं वृषं मृणालधवलं मेहन्तमिव बिभ्यतं वेपमानं पदैकेन सिदन्तं शुद्रताडितं गं च धर्मदुघं दीनं वृषं शुद्रपदाहतं विवस्तं साश्रुवदनं श्यामं यवसमीच्छतिं पप्रच्छरथमारूढ कीर्तस्वर परिच्छदं मेघगम्भीरया वाचा समारोपितकार्मुकः कस्त्वं मच्छरणे लोके बलां धंस्य बलान्बली नरदेवो शिवेशेण नटवत्कर्मणा द्विजः कस्त्वं कृष्णे गते दूरं सह गण्डिवधन्वना स्वच्छेस्य स्वच्छान् रहसि प्रहरन् वधधर्मसि त्वं वा मृणालधवलपादैर्न्यूनपदाचरन् वृषरूपेण किं कच्चित् देवो न परिखेदयन् न जातु पौरवेन्द्राणां दुर्दण्डपरिरम्भिते भूतलेऽनुपतन्त्यस्मिन् विना ते प्राणिनं शुचयः मा सौरभेयानुशुचे वेतु ते वृषणाद्भयं मा रोदिं रम्भभद्रं ते खलानं वैशस्तरी यस्य राष्ट्रे प्रजा सर्वा स्त्रस्यन्ते साधुभिः तस्य मत्तस्य नश्यन्ति कीर्तिरायुर्भगो गति एष राज्ञं परो धर्मो ह्यार्तानामार्तिनिग्रह अत एनं वधिष्यामि भूतद्रुहमसत्तमम् को वृश्चत्तव पादं स्त्रीन् सौरभेय चतुष्पद मा भुवं स्वादृश दृशाराष्ट्रे राज्ञं कृष्णानुवर्तिनम् आख्याहि वृषभद्रं व साधुनाम कृतागशम् आत्मवैरूप्यकर्तार पार्थानं कीर्तिदूषणं जनेनागस्यघं जुञ्जन् सर्वतस्य च मद्भयं साधूनां भद्रमेव स्यात् साधु दमने कृते अनागस्वस्विह भूतेषु च आसकृन्निरङ्कुश आहर्तास्मि भुजं सख्यात् दमर्त्यस्यापि सङ्गदं राज्ञो हि परमो धर्म स्वधर्मस्थानुपालनं शाश्वतन्याञ्जसा शस्त्र मनादप्युत्पथानिह धर्म उवाच एतद्व पाण्डवैयानं युक्तमर्ता भयं वच जेषां गुणगणै कृष्ण दत्याद्यो भगवन् कृत न वयं केशविज्जानि यतस्यु पुरुषर्षभ पुरुषं तं विजानीमो वाक्यभेदो विमोहिता केचिद् विकल्पवसना आहुरात्मानमात्मनः दैवमन्ये परे कर्म स्वभावमपरे प्रभुम् अप्रत्यर्क्या दनिर्देश्यादिति केष्वपि निश्चय अत्रानुरूपं राजर्षे बिमृश स्वमनीषया सुत उवाच एवं धर्मे प्रवदति स सम्राट् द्विजसत्तम समाहितेन मनसा विखेद पर्यचष्टतं राजोवाच धर्मं प्रविशि धर्मज्ञ धर्मसि वृषरूपध्रुव यदा धर्मकृतस्थानं सूचकस्यापि तद्भवेत् अथवा देवमायाया नूनं गतिरगोचरा चेतसो वचसाश्चापि भूतानामिति निश्चय तपशौचं दया सत्यमिति पादाकृते कृता अधर्मं सैस्त्रयो भग्न स्मय संगमदैस्तव इदानीं धर्मपादस्ते सत्यं निवर्तयेत् जत तं
जिघृक्ष्यत्यधर्मो य मन्रुते नैधिति धितकलि इयं च भूर्भगवता न्यसितोरुभारा सती श्रमीभिस्तत्पदन्यासै सर्वतः कृतकौतुका शोचत्य श्रुकला सद्भि दुर्भगे बोज्झिताधुना अब्रह्मण्या नृपव्याजा शूद्रा भोक्ष्यन्ति मामिति इति धर्मं महिं चैव सान्त्वयित्वा महारथः निशातमाददे खड्गं कलये धर्महेतवे तं जिघांसुमभिप्रेत्य विहाय नृपलाञ्छनं तत्पादमूलं शिरसा समगात् भयविह्वलः पतितं पादयोर्वीक्ष्य कृपया दीनवत्सल शरण्येनावधिश्लोक्य आह चेदं हसन्निव राजोवाच न ते गुडाकेश जशोधराणं बद्धाञ्जलिर्पे भयमस्ति किञ्चित् न वर्तितव्यं भवता कथञ्चन क्षत्रे मदीये त्वधर्मबन्धु त्वं वर्तमानं नरदेवदेहे स्वनुप्रवृत्त यमधर्मपूगः लोभनृतं चौर्यमनार्यममंहो ज्येष्ठा च माया कलहश्च दम्भ न वर्तितव्यं तदधर्मबन्धो धर्मेण सत्येन च वर्तितव्ये ब्रह्मावर्ते यत्र यजन्ति यज्ञेश्वरं यज्ञपिता न विज्ञः यस्मिन् हरिर्भगवा निज्यमान इज्यामूर्ति जजतं संतनोति कामानुमोघान् स्थिरजङ्गमान मन्तरबहिर्वायु हरिवैश्वात्मा सुत उवाच परीक्षितैवमादिष्ट सकलिर्जातवेपथुः तमुद्यता सीमाहेदं दण्डपाणिविवोद्यतं कलिरुवाच यत्र क्वचन वत्स्यामि सार्वभौम तवाज्ञया लक्ष्यते तत्र तत्रापि त्वामत्तेषु सरासनं तन्मे धर्मभृतं श्रेष्ठं स्थानं निर्देष्टुमर्हसि यत्रैव नियतो वत्स्य आतिष्ठं स्तेऽनुशासनं सुत उवाच अभ्यर्थी तस्तदा तस्मै स्थानानि कलये ददौ द्युतं पानं सुनः स्त्रिया यत्र धर्मचतुर्विधा पुनश्च जाचमानाय जाचरूपमदात् प्रभु ततन्नृतं मदं कामं रजो वैरं च पञ्चमम् अमुनि पञ्चस्थानानि ह्यधर्मप्रभव कलि औत्तरेयेण तत्तानि न्यवसत्तन्निदेशकृत् अथैतानि न सेवेत बुभुक्षु पुरुषः क्वचित् विशेषतो धर्मशीलो राजा लोकपतिर्गुरु वृषस्य नष्टं स्त्रीपादान् तपशौचं दयामिति प्रतिसन्ददा स्वस्य महिं च समवर्धय स एष एतर्ह्यध्यास्त आसनं पार्थिवोचितं पितामहेनोपन्यस्तं राज्ञारण्यं विवीक्षता आस्ते धुना स्वराजर्षि कौरवेन्द्र श्रियोल्लसन् गजाह्वये महाभागश्चक्रवर्ती बृहच्छ्रवा इत्थं भूतानुभावोऽयमभिमन्युसुतो नृप यस्य पालयत क्षोणिं यूयं सत्राय दीक्षितः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे कलिनिग्रहो नाम सप्तदशोऽध्यायः। श्रीकृष्णार्पणमस्तु। अथ अष्टादशोऽध्यायः। सुत उवाच यो वैद्रण्यस्त्रविप्लुष्टो न मातुरुदरेऽमृत अनुग्रहात् भगवत कृष्णस्याद्भुतकर्मण ब्रह्मकोपस्थिताज्जस्तु तक्षकात् प्राणविप्लवात् न सम्मोहोरुभयात् भगवत्यर्पिताशय उत्सृज्य सर्वतः संगं विज्ञाता जितसंस्थितिः वैयासकेर्जहौ शिष्यो गंगायां स्वं कलेवरं नोत्तमश्लोकवार्तानं जुषतं तत्कथमृतं स्यात् सम्भ्रमो अन्तकालेऽपि स्मरतां तत्पदाम्बुजं तावत् कलिर्न प्रभवेत् प्रविष्टोऽपि सर्वतः यावद्दिशो महानुर्व्या माभिमन्यव एकराट् जस्मिर्नहनि जरिहेव बन्धुवानुत्सर्जगां तदैवेहा नुवृत्तोऽसावधर्म प्रभव कलि नानुद्वेष्टि कलिं सम्राट् सारङ्गैव सारभु कुशलान्यासु सिद्ध्यन्ते ते नेतराणि कृतानि च किं नु बालेषु सूरेण कलिनाधिभिरुणा अप्रमत्त प्रमत्तेषु जो वृको नृषु वर्तते उपवर्णितमे तद्वा पुण्यं पारीक्षितं मया
वासुदेव कथोपेतमाख्यानं यदपृच्छत जा कथा भगवतो कथनीयोरु कर्मण गुणकर्माश्रया पुंभिः संसेव्यस्ता बुभुक्षुभिः ऋषयौचुः सुतजीव समासौम्य शाश्वती विर्षदं यश जस्त्वं शंससि कृष्णस्य मर्त्यानाममृतं हिना कर्मण्यस्मिन्नना स्वस्ते धूम्रात्मनं भवन् आपाययति गोविन्द पादपद्मासवं मधु तुलयामलवेनापि नो सर्गं न पुनर्भवम् भगवत्सङ्गिसङ्गस्य मर्त्यानं किमुताशिष को नाम तृप्येद् रसवित्कथायां महत्तमैकान्तपरायणस्य नन्तं गुणानामगुणस्य जग्मो जोगेश्वरो जे भवपद्ममुख्यः तन्नो भवन् वै भगवत्प्रधान महत्तमैकान्तपरायणस्य हरेरुदारं चरितं विशुद्धं शुश्रूषतं नो वितनोतु विद्वन् स वै महाभागवत परीक्षित् येनापवर्ग्याख्य मदब्रबुद्धिः ज्ञानेन वैया सखिशब्दितेन भेजे खजेन्द्रध्वजपादमूलं तन्न परं पुण्यमसंवृतार्थ माख्यानमत्यद्भुतयोगनिष्ठम् आख्यायनन्ता चरितोपपन्नं पारीक्षितं भागवताभिरामं सुतोवाच अहो वयं जन्मभृतद्यः स्म वृद्धानुवृत्त्यापि विलोमि जाता दौस्कुल्यमाधिं विधुनोति शीघ्रं महत्तमानामभिधानयोगः कुतः पुनर्गृणत नाम तस्य महत्तमैकान्तपरायणस्य ज्वलन्तशक्तिर्भगवानन्तो महद्गुणत्वाज्जमनन्तमाहु एतावतालं ननु सूचितेन गुणैरसम्यानतिसायनस्य हित्वैतरान् प्रार्थयतो विभूति यस्यङ्घ्रिरेणुं जुषते नभिसोः अथापि यत्पादनखावसृष्टं जगद्विरिञ्चोपहृतार्हणम्बः शेषं पुनत्य न्यतमो मुकुन्दात् को नाम लोके भगवत्पदार्थः जत्रानुरक्ता सहसैव धीरा व्यप्योह्य देहादिषु सङ्गमूढं व्रजन्ते तत्पादपरमहंस्यमन्त्यं यस्मिन् हिंसोपमश स्वधर्म्य अहं हि पृष्ठोर्ज्यमाणोद्भवद्भिराचक्ष्य आत्मा वगमोऽत्र जावन् नभो पतन्त्यात्मसमं पतत्रिण तथा समं विष्णुगतिं विपश्चित एकदा धनुरुद्यम्य विचरन् मृगयां वने मृगाननुगतः श्रान्तः ह्युद्धितः स्पृशितो भृशं जलाशयमचख्याण प्रविवेश तमाश्रमं ददर्श मुनिमासीनं सन्तं मीलितलोचनं प्रतिरुन्धेन्द्रियप्राणमनोबुद्धिमुपारमरतं स्थानत्रयात् परं प्राप्तं ब्रह्मभूतमभिक्रियं विप्रकीर्णजटाच्छन्नं रौरवेण जिनेन च विशुस्यात्तालुरुदकं तथा भूतमजाचत अलब्धण भूम्या दीरसम्प्राप्तार्घ्य सूनृतः अवज्ञातमिवात्मानं मन्यमानश्चुकोपः अभूतपूर्व सहसा क्षुत्ताड्भ्यां मर्दितात्मनः ब्राह्मणं प्रत्यबुद्ब्रह्मन् मत्सरो मन्युरेव च स तु ब्रह्म ऋषे रंसे गता सुमूरसं रगं रुषा विनिर्गच्छन्धनुष्कोट्या निधाय पुरमागमत् एषं के निभृता शेष करणो मिलिते क्षण मृषा समाधिरा होस्वेत् किं नु साक्ष्यत्र बन्धुभिः तस्य पुत्र अतितेजस्वी विहरन् बालकोर्भकै राज्ञाघं प्रापितं तातं श्रुत्वा तत्रेदमब्रवीत् अहो अधर्मपालीनं पिब्लं बलिभुजामिव स्वामिन्यघं यदा दास्यानं द्वारपानं सुनामिव ब्राह्मणै क्षत्रबन्धुरिः द्वारपालो निरूपितः स कथं तद्गृहे ध्वस्त सभण्डं भोक्तुमर्हति कृष्णे गते भगवते शास्तिर्ज्युत्पथगामिनं तद्भिर्नेशेतु नद्याः सास्मि पश्यत मे बलम् इत्युक्तारोसतं रक्ष्य वयस्यानुषिबालकः कौशिक्याप उपस्पृश्य भागभद्रं विससर्जः इति लङ्घितमर्यादं तक्षक सप्तमे हनि दंक्षति स्म कुलङ्गारं चोदितो मे तदद्रुहं
ततोऽभ्यत्याश्रमं बालो गले सर्पकलेवरं पितरां वीक्ष्य दुःखार्तो मुक्तकण्ठोरुरोधः सवा आङ्गिरसो ब्रह्मन् श्रुत्वा श्रुतविलापनम् उन्मील्य शनकैर्नेत्रे दृष्ट्वा स्वंसे मृतोरगम् विसृज्यं पुत्रं पप्रच्छ वत्स कस्माद्धीरोदसि केन वा ते अपकृता मित्युक्ता स न्यवेदयत् निशम्य सप्त मतादरहं नरेन्द्रं स ब्राह्मणा नात्मजामभ्यनन्दत् अहो बतं हो मद महदज्ञते कृता मळपीयसिद्रोहौरुर्दमो धृता न वै नृभिर्नरदेव पराख्यं सम्मातुमर्हस्य विपक्वबुद्धे जत्तेजसा दुर्विषहेण गुप्ता विन्दन्ति भद्राण्यकुतो भया प्रजा अलक्ष्यमाने नरदेवनाम्नि रथाङ्गपाणायवमङ्गलोका तदा हि चौरप्रचुरो विनङ्ख्य त्यरक्ष्यमाण विवरूथवत्क्षणा तदद्य न पापमुपेत्यनन्वयं जन्नष्टनाथस्य विशोर्विलुम्पकात् परस्परं घ्नन्ति सपन्ति भुञ्जते पशून् श्रियोऽर्थान् पुरुदस्य वो जनाः तदार्यधर्मश्च विलीयते नृणां वर्णाश्रमाचारयुतास्त्रयीमय ततोऽर्थकामाभिनिवेशितात्मनां सूनं कपीनामिव वर्णशङ्कर धर्मपालो नरपति सतो सम्राट् बृहच्छ्रवा साक्षान्महाभागवता भागवतो राजर्षि हयमे धयात् क्षुत्रुश्रमजुतो दीन नैवास्मच्छापमर्हति अपापेषु स्वभृत्येषु बालेनापक्वबुद्धिना पापं कृतं तद्भगवान् सर्वात्मा क्षन्तुमर्हति तिरस्कृता विप्रलब्धा सप्ता क्षिप्ता हता अपि नास्य तत्प्रतिकुर्वन्ति तद्भक्ता प्रभवोऽपि इति पुत्रकृताघेन स्वनुतप्तो महामुनि स्वयं विप्रकृतो राज्ञानैवाघं तदचिन्तयत् प्रायशः साधवो लोके परे द्वन्द्वेषु योजिताः न व्यथन्ति न हृष्यन्ति यत आत्मा गुणश्रयः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे विप्रशापोपलम्भनं नामोऽष्टादशोऽध्यायः श्रीकृष्णार्पणमस्तु यदक्षरं पदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर यस्य स्मृता च नामुक्त्या तपयज्ञक्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतं विष्णवे नमः विष्णवे नमः विष्णवे नमः विष्णुस्मरणात् सकलं परिपूर्णमस्तु मन्त्रतस्तन्त्रतश्छिद्रं देशकालारवस्तुतः सर्वं करोति निश्छिद्रं नाम संकीर्तनं तव हरिः ओं शान्तिः शान्तिः शान्तिः।